त्रिलोकदीपं सम्बुद्धं पूजयामि तमोदम् सुगन्धिकाय वदनम् अनन्तगुणगन्धिन सुगन्धिना पूजयामि तथागतं बुद्धातो जम्बुदीपेशुल् े बुद्धिम्बे सकलदसदिशे केशिधातु वन्दे सर्वेऽपि बुद्धं बोधि चैत्यं नमामि वन्दामि चैत्यं सबं सब्टाने सुरपटीरं सागरेन्द्रदातु महा बुद्धरूपं सकलं सदा सपदविचिरम् सुखाय अभयचित्तं निय कामं सुरतधमं सुखेम विरतयज सुजननेतं भीमरावं सरामि भीमरावं सरामि भीमरावं सरामि दिव्यत्नतु साधुवरदानतु आद्यकुल भूजयतु भीमराजा सकलविद्यापति ज्ञानसकसङ्गति शास्त्रशासनमति बुद्धितेजा मङ्गरा रतन सजनमुदारा भगवन वां सा करा भक्तजा चोदार संगरी हरि उरि रौद्ररूपा अगतिका स्मृतिजार्गसा राष्ट्रघटनाहृति शोभते भारती महामानव गोलकी सज्ञा शरणबुद्धासमि शरणब्रह्मासमि शरणसंगासमि भीमराजा भीमराजा भीमराजा

ङ्गलम् रक्षन्तु सदा सौन्ती भवन्तु ते सर्वमङ्गलं रक्षन्तु सर्वदेवता सर्वधर्मानुभावेन सदा सोती भवन्तु ते भवतु सर्वदेवता सर्वसङ्गानुभावेन सदा सौन्ति भवन्तु ते तनप्रियम् एव समीचतु सब्बे परन्तु चित्तशङ्कपा चन्दोपनो रसोयता हरिदारोके सम्पत्ति सब सम्पत्तिमेवच ततोणी वान सम्पत्तिमिनाते समीचतु सारदु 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 नमामि नम्भो नमामि जय